अग्निं वो विदन्तम् अध्वराणां पुरुतमम् अच्छानक्त्रे सहस्वते अग्निं वो विदन्तम् अध्वराणां पुरुतमम् अच्छानक्त्रे सहस्वते अग्निं वो विदन्तम् अध्वराणां पुरुतमम् अच्छानक्त्रे सहस्वते अग्निस्तिग्मे रशोचिषा यंसद्विश्वं न्यात्रिणम् अग्निर्नो वंसते रयिम् अग्निस्तिग्मे रशोचिषा यंसद्विश्वं न्यात्रिणम् अग्निर्नो वंसते रयिम् अग्निस्तिग्मे रशोचिषा यंसद्विश्वं न्यात्रिणम् अग्निर्नो वंसते रयिम् अग्ने मृडमहास्य आदेवयुं जनम् इयेतवर्षिरा सदम् अग्ने मृडमहास्य आदेवयुं जनम् इयेतवर्षिरा सदम् अग्ने मृडमहास्य आदेवयुं जनम् इयेतवर्षिरा सदम् अग्ने रक्षाणु अंहसः प्रतिष्वदेवरीषतः तपिष्ठैरजरोदः अग्ने रक्षाणु अंहसः प्रतिष्वदेवरीषतः तपिष्ठैरजरोदः अग्ने रक्षाणु अंहसः प्रतिष्वदेवरीषतः तपिष्ठैरजरोदः अग्नेयुङ्क्ष्वाहि ये तवाश्वासो देवसाधवः अरं वहन्त्याशवः अग्नेयुङ्क्ष्वाहि ये तवाश्वासो देवसाधवः अरं वहन्त्याशवः अग्नेयुङ्क्ष्वाहि ये तवाश्वासो देवसाधवः अरं वहन्त्याशवः नीत्वा रक्षविष्पते द्युमन्तं धीमहे वयम् सुवीरमग्न आहुता नीत्वा रक्षविष्पते द्युमन्तं धीमहे वयम् सुवीरमग्न आहुता नीत्वा रक्षविष्पते द्युमन्तं धीमहे वयम् सुवीरमग्न आहुता अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्यायम् अपाम्रेतांसि जिन्वति अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्यायम् अपाम्रेतांसि जिन्वति अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्यायम्
अपाम्रेतांसि जिन्वति। इममूषुत्वमस्माकम् सनिं गायत्रं नव्यांसम् अग्ने देवेषु प्रवोचः। इममूषुत्वमस्माकम् सनिं गायत्रं नव्यांसम् अग्ने देवेषु प्रवोचः। इममूषुत्वमस्माकम् सनिं गायत्रं नव्यांसम् अग्ने देवेषु प्रवोचः। तन्त्वा गोपवनो गिरा जनिष्टदग्न्यङ्गिरः सपावकः श्रुधीहवम्। तन्त्वा गोपवनो गिरा जनिष्टदग्न्यङ्गिरः सपावकः श्रुधीहवम्। तन्त्वा गोपवनो गिरा जनिष्टदग्न्यङ्गिरः सपावकः श्रुधीहवम्। परिवाजपतिः कवी अग्निर्हव्यान्यक्रमी दधद्रत्नानि दाशुषे। परिवाजपतिः कवी अग्निर्हव्यान्यक्रमी दधद्रत्नानि दाशुषे। परिवाजपतिः कवी अग्निर्हव्यान्यक्रमी दधद्रत्नानि दाशुषे।